ओम घणी सूर्याय नमः, ओम घणी सूर्याय नमः, ओम घणी सूर्याय नमः। ततो युद्ध परिश्रांतं समरे चिंतयास्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं देवतैश्च समागम्य द्रष्टुमभ्यागतोरणम् उपगम्याब्रवीद् राममगस्यो भगवान् सदा राम राम महाबाहो शणु गुह्यं सनातनं येन सर्वा नरीन् वत्स समरे विजयिष्यसे आदित्ये हृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपं नित्यमक्षयं परमं शिवम् सर्वमंगलमांगल्यं सर्वपापप्रणाशनं चिंताशोक प्रशमन मायुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको येष तेजस्वीरश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या अश्विनौ मरुतो मनुः वायुर्वह्निः प्रजाः प्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूखा गभस्तिमान् सुवर्ण सदशो भानुर्हिरण्यरेता दिवाकरः हरिदश्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथ्नः शम्भुस्त्वष्टा मारतण्डकोऽंशुमान् हिरण्यगर्भः शिशिरस्तप्नो हस्करो रविः अग्निगर्भोदितेः पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदि ऋग्यजुः सामपारगः घनवृष्टिरपाममित्रो विन्ध्यवीथिप्लवङ्गमः आतपी मण्डलीमृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणामधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मनः नमोऽस्तु ते नमः पूर्वाय गिरे पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारंगाय नमो नमः नमः पद्म प्रबोधाय प्रचंडाय नमोस्तुते ब्रह्मेशानाच्युतेशाय सूराय दित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नाय मितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय हरये विश्वकर्मणे नमस्तमो विनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तमेष सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां देवाश्च कृत्वश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वेषु परं प्रभुः एनमापत्सु कृच्छेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन्नावसीदति राघव पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यति अस्मिन् क्षणे महाबाहो
रावणं त्वं जयिष्यसि एवमुक्त्वा ततोऽगस्त्यो जगांस यथागतम्। एतच्छुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघव प्रयतात्मवान्। आदित्यं प्रेक्ष्य जप्त्वेदं परं हर्षं वाप्तवान्। त्रिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा जयार्थं समुपागमत् सर्वयत्नेन महता व्रतस्तस्य वदे भवत्। अथ रविर्वदन् निरीक्ष्य रामं मुदितमनः परमं प्रहर्षमाणः। निशिचरपति संक्षयं विदित्वा सुरगणमद्धगतो वचस्वरेति। ॐ घृणी सूर्याय नमः। ॐ घृणी सूर्याय नमः। ॐ घृणी सूर्याय नमः।